नमो नमः श्रीमात्रे नमः। ओम खं ब्रह्म। अद्य वयं गद्यकाव्यस्य द्वितीयभागस्य विषये आलोचनां कुर्मः। अद्य गद्यकाव्यस्य द्वितीयभागस्य विषयस्य नाम भवति वासवदत्ता। तर्हि आयान्तु विषयारम्भं कुर्मः। वासवदत्ता एकं गद्यकाव्यं भवति। वासवदत्ता गद्यकाव्यं सुबन्धुः एव अरचयत्। वासवदत्ता गद्यकाव्ये मुख्यरूपेण वासवदत्ता कंदर्पकेतोः प्रेमकथा वर्णिता अस्ति। कंदर्पकेतुः स्वप्ने वासवदत्ताम् अपश्यत्। वासवदत्ता कुसुमपुरस्य राजकन्या आसीत्। स्वप्ने वासवदत्ता कंदर्पकेतुम् अपि अपश्यत्। कंदर्पकेतोः वासवदत्तायाः अन्वेषणार्थम् अगच्छत्। स्वप्नदृष्टायाः वासवदत्तायाः अन्वेषणार्थम् अयं कंदर्पकेतुः अपि गतवान्। कंदर्पकेतुः स्वमित्रेण मकरन्देन सह वासवदत्तायाः अन्वेषणार्थम् अगमत्। कंदर्पकेतु मकरन्दौ उभौ मिलित्वा वासवदत्ताम् अन्वेष्टुं विन्ध्याचलं प्रति अगच्छताम्। वासवदत्ता स्वप्नेऽपि कंदर्पकेतुम् अद्राक्षीत्। वासवदत्ता कुसुमपुरस्य राजकन्या भवति। सा च वासवदत्ता तस्मिन् कंदर्पकेतौ सौन्दर्ये आकृष्टा आसीत्। कंदर्पकेतुः अपि तस्यां वासवदत्तायां सौन्दर्ये आकृष्टः अभवत्। कंदर्पकेतुः विन्ध्याचलपर्वतं प्रति अगच्छत्। सूकसारिकयोः संवादं कंदर्पकेतुः विन्ध्याचलपर्वते अशृणोत्। कंदर्पकेतुः विन्ध्याचलपर्वतात् सुखसारिकयोः संवादः श्रुतवान् आसीत्। सुखसारिका संवादः वासवदत्ता गद्यकाव्ये एव वर्तते। वासवदत्तया सह कंदर्पकेतु मकरन्दौ द्वौ अपि मिलितवन्तौ। वासवदत्तया सह मेलनात् परं कंदर्पकेतुः मायाश्वमासुगम् आरुह्य तया वासवदत्तया सह तस्मात् विन्ध्याचलपर्वतात् निरगमत्। आसु मायाश्वः वासवदत्ता गद्यकाव्ये वर्णितः अस्ति। विन्ध्याटव्यां वासवदत्ता
कंदर्पकेतु द्वौ विश्रांतिम अकुरुताम। निद्रितं कंदर्पकेतुम विहाय विंध्याटव्यां वासवदत्ता वनशोभां द्रष्टुम एव अगच्छत्। विंध्यवने वासवदत्तां किराताः बंधनम् अकुर्वन्। वासवदत्तां प्राप्तुं ते सर्वे किराताः परस्परयोर्मध्ये विवादम् अकुर्वन्। विवदमानानां किरातानां विवादं दृष्ट्वा अवसरं प्राप्य इयं वासवदत्ता किरातेभ्यः दूरं पलायितवती। स्त्री निषिद्ध आश्रमस्य वर्णना वासवदत्ता गद्यकाव्ये कृता अस्ति। यस्मिन् समये इयं वासवदत्ता विंध्याचलात् पलायितवती ततः परं सा स्त्री निषिद्ध आश्रमे एव प्रवेशम् अकरोत्। स्त्री निषिद्ध आश्रमे प्रविष्टायां सत्यां वासवदत्ता शीलायां परिणीता अभवत्। वासवदत्ता स्त्री निषिद्धाश्रमे शीलया परिणीता जाता। अनुपस्थितायाः वासवदत्तायाः अन्वेषणाय कंदर्पकेतुः प्रयत्नम् अकरोत्। वासवदत्ताम् अन्विष्य कंदर्पकेतुः स्त्री निषिद्धाश्रमम् आप्नोत्। स्त्री निषिद्ध मुनि आश्रमस्य शिलायाः निकटे कंदर्पकेतुः उपविवेश। कंदर्पकेतुः स्त्री निषिद्धाश्रमस्य निकटे शिलाम् अस्पृशत्। यदा कंदर्पकेतुः शिलाम् अस्पृशत् तदा सा शिला वासवदत्तात्वेन परिणीता अभवत्। वासवदत्ता स्वस्याः पूर्व शरीरम् अवाप्नोत्। वासवदत्तायाः निज शरीर प्राप्तेः कारणं भवति कंदर्पकेतोः करस्पर्शनम्। यदा वासवदत्ता स्वशरीरम् अवाप्नोत् तदा कंदर्पकेतुम् अन्वेष्टुं स्त्रीनिषिद्धाश्रमं प्रति कंदर्पकेतोः मित्रं मकरन्दः समागतवान्। बाणभट्टः हर्षचरित ग्रंथे सुबंधु विषये इत्थं कथयति। कवीनामगलद् वयोः नूनं वासवदत्तया शक्येव पाण्डुपुत्राणां गतया कर्णगोचरम्। महाभाष्यकार पतंजलिः वासवदत्ता गद्यकाव्यस्य विषये एवं कथयति। बहुलं लुग्वक्तव्यः वासवदत्ता सुमनोहरा न च भवति भैमरथी। समुद्रगुप्तः कृष्णचरित महाकाव्ये वासवदत्ता विषये इत्थम् आह। जयत्ययं पूर्णकलाः कविकीर्तिसुधाकराः
अकलंको ससाम्बोधि मुद्वर्तयति च सदा। अवंति सुंदरी कथायां वासवदत्ता विषये दंडी इत्थम अवदत्। शुबंधु किल निष्क्रांतो बिंदुसारस्य बंधनात् तस्यैव हृदयं बद्ध्वा वत्सराजो। सुबंधुः मगधराजस्य बिंदुसारस्य सभापंडितः आसीत्। बिंदुसारः चंद्रगुप्तमौर्यस्य पुत्रः भवति। अशोकस्य पिता अयं बिंदुसारः आसीत्। बिंदुसारस्य समयः विक्रमपूर्व तृतीय शतकं भवति। 241 296। यदि बिंदुसारस्य समयः विक्रमपूर्व तृतीय शताब्दी भवति तर्हि सुबन्धोः समयः विक्रमपूर्व तृतीय शतकम् एव भवति। समुद्रगुप्तस्य मतानुसारं सुबन्धोः इतोपि एका कृतिः नाम ग्रन्थः वर्तते। तस्य ग्रन्थस्य नाम वत्सराजचरितम्। इदं वत्सराजचरितम् एकं नाटकं भवति, परन्तु सम्प्रति तन्नाटकं न उपलभ्यते। प्रत्यक्षरश्लेषमय गद्यकाव्यम् अयं सुबन्धुः रचयति। अस्मात् अयं सुबन्धुः वासवदत्ता गद्यकाव्ये कथयति। सरस्वती दत्तवरप्रसादश्चक्रे सुबन्धुः सज्जनैकबन्धुः प्रत्यक्षरश्लेषमय प्रबन्धविन्यास वैदग्ध्यनिधि निबन्धनम्। गौड़वध अथवा गौड़वह इति प्राकृतकाव्ये वाक्पतिराजः गद्यकाव्यकारं सुबन्धुम् अपि अस्मरत्। अतः स वाक्पतिराजः कथयति सौबन्धवे अबन्धम्मि हारिबंदे अ आणदे। राघव पांडवीये कविराज विश्वनाथः सुबन्धु विषये एवं उल्लिखति। सुबन्धु पाणभट्टाश्च कविराज इति त्रयः वक्रोक्ति मार्ग निपुणाः चतुर्थो विद्यते न वा। भर्तृमेण्ठः अयं भवति सभाकविः। स च भर्तृमेण्ठः अथवा सभाकविः सुबन्धु विषये एवं अब्रवीत्। सुबन्धौ भक्तिर्न क इह रघुकारे न रमते। धृति दासी पुत्रे हरति हरिश्चंद्रोपि हृदयं। विशुद्धोक्ति शूराः प्रकृति शुभगा भारविगिरा स्तथात्यन्तः मोदं कमपि भवभूतिर्वितनुते। वासवदत्ता गद्यकाव्यस्य मंगलाचरणम् एवं भवति यथा करवदर सदृशमखिल भुवनत्रयं यत्प्रसादात् कवयः पश्यन्ति सूक्ष्ममतयः सा जयति सरस्वती देवी। वासवदत्ता गद्यकाव्यस्य मंगलपद्ये नमस्कारात्मकं मंगलाचरणं वर्तते। यतोहि तत्र जयति इति पदं वर्तते, पुनः सरस्वती इति पदं वर्तते।
तर्हि एताभ्यां द्वाभ्यां शब्दाभ्यां प्रतीयते अत्र नमस्कारात्मक मंगलाचरणं भवति। वासवदत्ता गद्यकाव्ये नायकः कंदर्पकेतुः अस्ति। वासवदत्ता गद्यकाव्ये नायिका वासवदत्ता भवति। वासवदत्ता गद्यकाव्ये कंदर्पकेतोः पितुः नाम चिंतामणिः आसीत्। कंदर्पकेतोः मित्रस्य नाम वासवदत्ता गद्यकाव्ये मकरन्दः भवति। वासवदत्ता गद्यकाव्य मंगलाचरणे आर्याछन्दः वर्तते। तर्हि अद्य एतावत् पर्यन्तं वासवदत्ता गद्यकाव्यस्य विषये वयं ज्ञातवन्तः। तर्हि श्वः तृतीयः भागस्य विषये आलोचनां करिष्यामः। अस्मात् सर्वेभ्यः धन्यवादाः। नमो नमः।